सर्वेभ्यः नमो नमः। अस्माकं सिद्धान्तकौमुद्याः भादिप्रकरणवर्गे सर्वेभ्यः हार्दं स्वागतम्। पूर्वस्मिन् वर्गे अस्माभिः आत्मनेपदसंज्ञाविधायकं सूत्रम् अधीतमासीत्। तच्च सूत्रम् अनुदात्तङेत आत्मनेपदम्। तस्य सूत्रस्य कः अर्थः इति चेत् उपदेशे यः ङीत् तदन्तात् अनुदात्ते तश्च धातोः लस्य स्थाने आत्मनेपदं भवति इति अस्माभिः पूर्वस्मिन् वर्गे अधीतम् आसीत्। तत्रैव कश्चित् विचारः चलति स्म। तं विचारम् अधुना उपस्थापयामि। अयं विचारः जातः आसीत् मन्ये। अस्मिन् सूत्रे उपदेशे इत्यस्य अनुवृत्तिः भवति, एवञ्च उपदेशग्रहणं किमर्थम् इति अस्माभिः उक्तमासीत्। एवं किल? आम्। तर्हि इतः परं कश्चित् विचारः अस्ति। तत्र अ- अस्य सूत्रस्य बालमनोरमायाम् अयं विचारः उपस्थापितः अस्ति। तत्र धातोः इत्यस्य अनुवृत्तिः क्रियते, एवञ्च धातोः इत्यस्य अनुवृत्तिसत्त्वेपि तच्च अत्र विशेष्यपदं भवति, तस्य च विशेषणं भवति ङितः इति। अधुना ङितः इत्यस्य विशेषणत्वात् तस्मिन् अंशे एव तदन्तविधिः स्वीक्रियते। अनुदात्तेतः इत्यस्मिन् अंशे तदन्तविधिः न स्वीक्रियते प्रयोजनाभावात्। एवञ्च ङिदंशे तदन्तविधिसत्त्वात् उपदेशे यः ङेत् तदन्तात् धातोः लस्य स्थाने आत्मनेपदं भवति इति सूत्रस्य अर्थः आयाति। एवं किल? अतः आत्मनेपद विधायकं सूत्रम् अस्माभिः अधीतमासीत्। तत्रैव ङिदंशे तदन्तविधेः फलं किं, तदन्तविधिः न क्रियते चेत् कः दोषः इति अत्र उच्यते। ङिदंशे तदन्तविध्यभावे तु बहुयते इत्यादौ सनाद्यन्ताः इति धातुसंज्ञकात् यङन्तात् आत्मनेपदं न स्यात् इति बालमनोरमायां लिखितमस्ति। यदि ङिदंशे तदन्तविधिः न स्वीक्रियते तदा अस्माकम् एकं रूपं भवति बहुयते इति। तत्र भूधातोः भूसत्तायाम् इति धातोः पौनःपुन्यार्थे यं प्रत्ययः भवति। तत्र यं प्रत्यय विधायकं सूत्रम् अत्रैव लिखितमस्ति। धातोरेकाचो हलादेः क्रियासमभिहारे यम्। अस्य सूत्रस्य अयम् अर्थः अस्ति, एकाच यो धातुर्हलादिः क्रिया समभिभारे वर्तते तस्मात् यं प्रत्ययो भवति इति। एवञ्च अनेन सूत्रेण पौनःपुन्यार्थे धातोः यं प्रत्यये सति भू य इति स्थितिः भवति। यं प्रत्ययस्य नकारः इत्संज्ञकः अस्ति हलन्त्यम् इति सूत्रेण, तस्य तस्य लोपः इति सूत्रेण लोपे सति भू य इति स्थितिः भवति। अधुना तस्यैव प्रक्रियाकार्ये एवं भू भू य इति स्थितिः भवति। अत्र पुनः गुणो यं लोको इति सूत्रेण अभ्यासस्य वर्णस्य गुणे उकारे बो भूय इति स्थितिः भवति। अधुना बो भूय इत्यस्य सनाद्यन्ताः धातवः इति सूत्रेण धातुसंज्ञा अस्ति। अधुना अस्मात् विहितस्य लस्य स्थाने आत्मनेपदसंज्ञकप्रत्ययस्य प्राप्तिः भवति उत परस्मैपदसंज्ञकप्रत्ययस्य प्राप्तिः भवति इति चेत् यदि ङिदंशे तदन्तविधिः न स्वीक्रियते तदा अत्र बहुय इति समुदायः ङिदन्तः नास्ति। तत्र यं प्रत्ययः एव ङिदस्ति, क्षम्यतां, बहुय इति समुदायः ङिदन्तः अस्ति। ङित् यकारमात्रमस्ति, यम् इति प्रत्ययः एव ङिदस्ति। अतः अत्र यदि उच्यते उपदेशे यः ङित् ततः लस्य स्थाने आत्मनेपदं भवति, तर्हि उपदेशे अत्र ङिदस्ति य, तस्मात् लकारः विहितः नास्ति। बहुय इति समुदायात् लकारः विहितः अस्ति, स च समुदायः ङित् नास्ति किन्तु ङिदन्तः अस्ति। अधुना बहुय इति समुदायात् आत्मनेपदसंज्ञकप्रत्ययस्य तत्र विहितस्य लस्य स्थाने आत्मनेपदप्रत्ययस्य प्राप्तिः न स्यात्, ततश्च बहुयते इति रूपं न स्यात्।
अतः अत्र गीतांशे तदन्तविधिः स्वीकृतः अस्ति। तदेव लिखितमस्ति गीतांशे तदन्तविध्यभावे तु बोभूयते इत्यादौ सनाद्यन्तः इति धातुसंज्ञकात् यमन्तात् आत्मनेपदं न स्यात्। एवं अतः गीतांशे अत्र तदन्तविधिः स्वीकृतः अस्ति। तत्र अनुदात्तेतः इत्यत्र प्रयोजनभावात् तदन्तविधिः न स्वीकृतः अस्ति। गीतः इत्येव उक्तौ तु यदि गीतः लस्य स्थाने आत्मनेपदसंज्ञक प्रत्ययः भवति इति उच्यते, तदा अत्र यङ् प्रत्ययः एव गीत अस्ति। तस्मात् विहितस्य लस्य लत्वमेव नास्ति, यतोहि लट् लकारः बभूय इति धातोः विहितः अस्ति। अतः बभूय इत्यस्मात् आत्मनेपदसंज्ञक प्रत्ययस्य प्राप्तिः न भवति। तदेव उक्तम्। गीता इत्येव उक्तौ यङो ङित्वेपि तदन्तस्य धातोः ङित्वा भावात् आत्मनेपदं न स्यात्। यद्यपि यङ् प्रत्ययः ङित् अस्ति, परन्तु बभूय इति धातुः ङित् नास्ति, ङिदन्तः अस्ति। अतः तस्मात् प्राप्तिः न स्यात्। अतः एव अत्र गीतांशे तदन्तविधिः स्वीकृतः अस्ति। एवञ्च अनुदात्तेतः धातोः उपदेशे यः ङित् तदन्ताच्च धातोः विहितस्य लस्य स्थाने आत्मनेपदं भवति इति सूत्रार्थः आयाति। एवं अत्र सूत्रे अवशिष्टः विचारः आसीत्, सः विचारः उपस्थापितः अस्ति। अधुना इतः परम् अस्माकं सूत्रमस्ति स्वरित इतः कर्तभिप्राये क्रियाफले। एतदपि आत्मनेपद विधायकम् अपरमेकं सूत्रमस्ति। अत्र सूत्रे स्वरित इतः इति पञ्चम्यन्तं पदमस्ति, कर्तृभिप्राय इति सप्तम्यन्तं पदमस्ति, क्रियाफले इत्यपि सप्तम्यन्तं पदमस्ति। अत्र उपदेशे जनुनासिक इति सूत्रात् उपदेशे इति सप्तम्यन्तम् अनुवर्तते। भूवादयो धातवः इत्यस्मात् धातवः इत्यनुवृत्तं पञ्चम्यन्ततया विपरिणम्यते, ततश्च धातोः इति लभ्यते। किंच अनुदात्तगीता आत्मनेपदम् इति सूत्रात् प्रथमान्तं विधेयबोधकम् आत्मनेपदम् इति अनुवर्तते। अत्र आत्मनेपद ग्रहण लभ्यमस्ति लस्य इति, यतोहि तिङां लादेशत्व नियमः अस्ति। एवञ्च आत्मनेपद ग्रहणादेव अत्र लस्य इति अध्याह्रियते। अत्र स्वरित इतः इत्यत्र स्वरितश्च इया च इति स्वरित इयौ तौ इतौ यस्य तत् स्वरित इत्, तस्मात् स्वरित इतः। अत्र गकारः जातः, टङ्कणदोषः सञ्जातः अस्ति। तस्मात् स्वरित इतः। अत्रापि द्वन्द्वान्ते श्रूयमाणत्वात् इच् शब्दस्य प्रत्येकं सम्बन्धः भवति, तेन स्वरितेतः इतः इति लभ्यते। अत्रापि उपदेशे किंच धातोः इति उपदेशे इति अंशः इत् इत्यत्रैव अन्वेति। किंच धातोः इतः इति धातोः इत्यस्य विशेषणमस्ति, अतः तदन्तविधिः भवति। एवञ्च स्वरितेतः उपदेशे यः इत् तदन्ताच्च धातोः इत्यर्थः आयाति। अतः सूत्रार्थः भवति उपदेशे यः इत् तदन्तात् स्वरितेतश्च धातोः लस्य स्थाने आत्मनेपदं भवति। अधुना सूत्रे अपरमपि एकं पदमस्ति क्रियाफले इति। तस्य कः अर्थः इति चेत् अत्र कर्तारम् अभिप्रैति गच्छति इत्यर्थे इति विग्रहे कर्मण्यन् इति सूत्रेण अण् प्रत्यये सति कर्तृभिप्रायम् इति शब्दः निष्पद्यते। तस्मिन् कर्तृभिप्राये अधुना क्रियाफले कर्तृभिप्राये इत्यस्य कर्तृगामिनी इत्यर्थः अस्ति। क्रियाफले इत्यस्य क्रियायाः फलं क्रियाफलम्। अत्र क्रियाफलत्वेन किं विवक्षितमिति अग्रे उच्यते। अधुना क्रियाफले इति कर्तृभिप्राय इत्यस्य विशेषणमस्ति। एवञ्च कर्तृभिप्राये क्रियाफले सति इत्यर्थः आयाति, नाम कर्तृगामिनी क्रियाफले इत्यर्थः। अधुना संपूर्ण सूत्रस्य अर्थः भवति उपदेशे यः ङित् तदन्तात् स्वरितेतश्च धातोः लस्य स्थाने आत्मनेपदं भवति कर्तृगामिनी क्रियाफले। कर्तृभिप्राय इत्यस्य अर्थः भवति कर्तृगामिनी। कर्तारम् अभिप्रैति इति विग्रहे कर्मण्यन् इति सूत्रेण अण् प्रत्यये सति कर्तृभिप्रायम् इति शब्दः निष्पद्यते। तस्यैव सप्तम्येकवचने कर्तृभिप्राये अर्थात् कर्तृगामिनी इत्यर्थः। एवं आहत्य अयं सूत्रार्थः भवति
अधुना अत्र सूत्रे सूत्रार्थः अत्र लिखितः अस्ति उपदेशे यः ईत् तदन्तात् स्वरितेतस्य धातोः लस्य स्थाने आत्मनेपदं भवति कर्तृगामिनि क्रियाफले। अधुना अत्र क्रियाफलत्वेन किं विवक्षितम् इति चेत् क्रियाफलत्वेन क्रिया नाम धातुवाच्य क्रिया इति अस्ति। अधुना क्रियायाः फलम् इत्युक्ते तत्र धातुवाच्य फलमस्ति उत लौकिक फलमस्ति इति चेत् क्रियाफल शब्दस्य कः अर्थः अत्र इति उच्यते। एवंच लोकतः वेदतः यदुद्देशेन क्रियाप्रवृत्तिः तदेव अत्र क्रियाफलम् न तु धातुवाच्य फलम्। अधुना अत्र क्रियाफल शब्देन लौकिकं यत् फलमस्ति तदेव विवक्षितमस्ति न तु धातुवाच्य फलम्। यदि धातुवाच्य फलमेव अत्र क्रियाफलत्वेन विवक्षितं स्यात् तदा अकर्मकेषु एव अस्य प्रवृत्तिः स्यात्, सकर्मकेषु तु तस्य कर्तृगामित्व असंभवात्। ये धातवः सकर्मकः सन्ति तत्र धातुवाच्य फलं कर्मगामी एव भवति न तु कर्तृगामी। यत् अकर्मक धातुषु एव धातुवाच्य फलं कर्तृगामी भवति, अतः अकर्मकेषु एव अस्य सूत्रस्य प्रवृत्तिः स्यात्, सकर्मक धातुषु अस्य प्रवृत्तिः न स्यात्। अतः अत्र क्रियाफल शब्देन लौकिक फलमेव विवक्षितमस्ति। यदि धातुवाच्य फलम् इष्टं स्यात् तदा सकर्मकेषु धातुवाच्य फलं कर्मगामी एव भवति इत्यतः सकर्मकेषु अस्य प्रवृत्तिः न स्यात्। एवञ्च अत्र क्रियाफल शब्देन लौकिकमेव क्रियाफलं विवक्षितम् अस्ति। नाम यदुद्देशेन क्रियाप्रवृत्तिः तदेव अत्र क्रियाफलम्। तादृश क्रियाफले कर्तृभिप्राये नाम कर्तृगामिनि क्रियाफले एव धातोः लस्य स्वरितेतः उपदेशे यः ईत् तदन्ताच्च धातोः लस्य स्थाने आत्मनेपदं भवति इति सूत्रार्थः आयाति। अधुना अस्य सूत्रस्य उदाहरणं किं तत् पश्यामः। तत्र स्वरितेतः इत्यस्य उदाहरणम् अस्ति। तत्र एकः धातुः अस्ति यज यज देवपूजा संगति करणदानेषु। अत्र यज इत्यत्र जकारोत्तरः यः अकारः अस्ति सः स्वरितः अस्ति किञ्च अनुदात्तः अस्ति इत्यतः तस्य उपदेशे जनुनासिक इति सूत्रेण इत्संज्ञा भवति, तस्य लोपः इत्यनेन लोपे यज इति अवशिष्यते। अधुना यज धातुः स्वरितेत् अस्ति। एवञ्च स्वरितेत् धातोः यज धातोः यदा तस्य क्रियाफलं यदा कर्तृगामी भवति तदा आत्मनेपदं भवति। एवञ्च भक्तः देवं यजते इति अत्र आत्मनेपदं दृश्यते इति वाक्यप्रयोगः भवति। अर्थात् भक्तः अत्र देवपूजनस्य यत् फलं तत् फलं कर्तृगामी अस्ति। अत्र भक्तः कर्ता अस्ति। एवञ्च भक्तगामी एव अत्र यत् इष्टं फलम् अस्ति तद् भक्तगामी अस्ति इत्यतः कर्तृगामी फलत्वात् स्वरितेतः धातोः आत्मनेपदं विहितम् अस्ति। ततश्च भक्तः देवं यजते इति वाक्यप्रयोगः। यदा तु लौकिकं यत् फलम् अस्ति तत् फलं यदा परगामी भवति तदा परस्मैपदं भवति, आत्मनेपदं न भवति। यथा होता याज्यया यजति। अधुना अत्र यजनस्य यत् फलं तत् होत्रिगामी नास्ति किन्तु यजमानगामी अस्ति इत्यतः कर्तृगामित्वभावात् यद्यपि यज धातुः स्वरितेत् अस्ति तथापि फलस्य क्रियाफलस्य कर्तृगामित्वभावात् न आत्मनेपदं किन्तु परस्मैपदम् एव भवति। एवञ्च होता याज्यया यजति इति प्रयोगः। तत्रैव अपरम् उदाहरणमस्ति देवदत्तः ओदनं पचते। अधुना अत्र पच धातुः डु पचस् पाके इति पच धातुः अस्ति। अत्रापि चकारोत्तरः यः अकारः अस्ति सः स्वरितः अस्ति, तस्य च इत्संज्ञा भवति, अतः पच धातुः स्वरितेत् अस्ति। एवञ्च पच धातोः प्रयोगे पच धातोः विहितस्य लस्य स्थाने आत्मनेपदं भवति यदा तत् क्रियाफलं कर्तृगामी भवति। एवञ्च पच धातोः लौकिकं फलं भवति क्षुन्निवृत्तिः। ततश्च तस्याः क्षुन्निवृत्तेः यदि कर्तृगामित्वम् इष्यते तदा आत्मनेपदं भवति। एवञ्च देवदत्तः ओदनं पचति इत्यत्र पचनस्य यत् फलं तत् अत्र देवदत्तगामी अस्ति, कर्तृगामी अस्ति इत्यतः
अत्रापि आत्मनेपदं विहितमस्ति देवदत्तः ओदनं पचते। यदा तु परस्य क्षुण्णिवृत्तये पचनं करोति तदा परस्मैपदमेव भवति, यदा यथा भृत्यः ओदनं पचति। अधुना भृत्यः स्वस्य क्षुण्णिवृत्तये पाकं न भृत्यः पाकं न करोति, किन्तु स्वामिनः क्षुण्णिवृत्तये पाकं करोति इत्यतः पाकस्य फलस्य क्षुण्णिवृत्तेः निवृत्तिरूपस्य फलस्य परगामित्वात् अत्र परस्मैपदमेव विहितमस्ति, एवञ्च भृत्यः ओदनं पचति इति प्रयोगः भवति। तत्रैव उपदेशे यः ईत् तदन्तात् उदाहरणमस्ति, तत्र धातुः अस्ति डुक्रीकरणे। अत्रापि क्री मात्रम् अवशिष्यते। अत्र क्री धातुः ईत् अस्ति। अत्र व्यपदेशीभवत् भावेन क्री धातुः एव तदन्तत्वं व्यपदिश्यते। ततश्च क्री धातुः उपदेशे यः ईत् तदन्तः अस्ति। अत्र क्री धातुः यत् लौकिकं फलं तत् फलं यदि कर्तृगामी भवति भक्तगामी भवति तदा आत्मनेपदं भवति। ततश्च भक्तः अर्चनं कुरुते। अत्र अर्चनस्य यत् फलं लौकिकं फलं तद् भक्तगामी अस्ति इत्यतः क्रियाफलस्य कर्तृगामित्वात् आत्मनेपदं जातमस्ति, एवञ्च भक्तः अर्चनं कुरुते, स्वस्य कृते अर्चनं कुरुते इत्यर्थः। यदा तु पुरोहितः अर्चनं करोति यजमानस्य कृते तदा क्रियाफलस्य परगामित्वात् तत्र परस्मैपदं भवति। ततश्च पुरोहितः अर्चनं करोति इति वाक्यप्रयोगः भवति। एवञ्च स्वरित इतः कर्तव्यप्राये क्रियाफले इति सूत्रस्य विषयः अस्ति। अधुना आत्मनेपद संज्ञक प्रत्ययानां विधानं कस्मात् भवति इति अस्माभिः ज्ञातमस्ति। सम्प्रति परस्मैपद संज्ञकानां प्रत्ययानां कस्मात् विधानम् अस्ति, अतः परस्मैपद विधायकं सूत्रम् आयाति शेषात् कर्तरि परस्मैपदमिति। अत्र सूत्रे त्रीणि पदानि सन्ति। तत्र शेषात् इति पञ्चम्यन्तम् अस्ति, कर्तरि इति सप्तम्यन्तम् अस्ति, परस्मैपदम् इति प्रथमान्तम् अस्ति। परस्मैपदम् अत्र विधेयबोधकं पदम्। अत्रापि सूत्रे धातोः इत्यस्य अनुवृत्तिः भवति, नाम भूवादयो धातवः इत्यस्मात् धातवः इति आगच्छति, तस्य विभक्ति विपरिणामेन धातोः इति आयाति। अत्रापि लस्य इत्यस्य अध्याहारः भवति। एवञ्च शेषात् कर्तरि शेषात् लस् धातोः लस्य कर्तरि परस्मैपदम् इति सूत्रगत पदयोजना भवति। तत्र शेष इति पदस्य कः अर्थः इति चेत् वैयाकरण संप्रदाये उक्ताद् अन्यः शेषः इति उच्यते। एवञ्च अत्र किम् उक्तम् इति चेत् तत्र आत्मनेपद निमित्तम् उक्तमस्ति, तद्भिन्नः एव अत्र शेषपदार्थः अस्ति। एवञ्च शेषात् नाम आत्मनेपद निमित्तहीनात् इत्यर्थः। ततश्च सूत्रार्थः भवति आत्मनेपद निमित्तहीनात् धातोः लस्य स्थाने कर्तरि परस्मैपदं स्यात् इति। अधुना अस्य सूत्रस्य किम् उदाहरणम् इति पश्यामः। ततः पूर्वं परिष्कृतसूत्रार्थमपि पश्यामः। अत्र आत्मनेपद निमित्तहीनात् धातोः परस्मैपदं भवति इति उक्तमस्ति। तत्र आत्मनेपद निमित्तं किम् इति चेत् द्वाभ्यां सूत्राभ्याम् अस्माभिः अधीतमस्ति। तत्र प्रथमं सूत्रं भवति अनुदत्तं यत् आत्मनेपदं, द्वितीयं सूत्रं भवति स्वरित इतः कर्तव्यप्राये क्रियाफले। एवञ्च आभ्यां सूत्राभ्याम् आत्मनेपदस्य विधानं भवति। तत्र च आत्मनेपद निमित्तम् उक्तमस्ति। तत्र प्रथमसूत्रे आत्मनेपद निमित्तत्वेन किम् उक्तम् इति चेत् अनुदात्तेत् किञ्च उपदेशे योगित् तदन्तः। एवञ्च आत्मनेपद निमित्तद्वयम् अत्र उक्तमस्ति। द्वितीय सूत्रे स्वरित इतः कर्तव्यप्राये क्रियाफले इत्यत्र कर्तृगामी फलक क्रियावृत्तिः स्वरितेत् आत्मनेपद निमित्तः अस्ति। एवञ्च कर्तृगामी फलक क्रियावृत्तिः उपदेशे योगित् तदन्तश्च आत्मनेपद निमित्तः अस्ति। एवञ्च एतेभ्यः यः भिन्नः धातुः सः एव परस्मैपद निमित्तः भवति, आत्मनेपद निमित्तहीनः भवति। तस्मात् धातोः लस्य स्थाने कर्तरि अर्थे परस्मैपदं भवति। ततश्च परिष्कृत सूत्रार्थः भवति अनुदात्तेत् भिन्नात् उपदेशे योगित् तदन्त भिन्नात्
कर्तृगामी फलक क्रियावृत्ति स्वरितेद भिन्नात् उपदेशे योगित तदंत भिन्नात् कर्तृगामी फलक क्रियावृत्तेः धातोः लस्य स्थाने कर्तरि परस्मैपदं भवति। अधुना अयं परिष्कृत सूत्रार्थः आयाति। ततश्च अस्माभिः भूधातोः अत्र रूपाणि दृश्यन्ते। तत्र भूधातोः अस्माभिः दृष्टमासीत् यत् वर्तमानकालिक कालीन व्यापारवाचकात् भूधातोः वर्तमाने लट् इति सूत्रेण लटि अनुबंध लोपे भू ल इति स्थितिः आसीत्। अधुना लस्य स्थाने कस्य प्रत्ययस्य प्राप्तिः इति वयं पश्यामः। तत्र भूधातुः भादिगणीयः प्रथमः धातुः अस्ति, अतः तस्य भूवादयो धातवः इति सूत्रेण धातुसंज्ञा भवति। अयञ्च भूधातुः अनुदात्तेद् भिन्नः अस्ति, किंच गिदन्त भिन्नः अस्ति, स्वरितेद् भिन्नः अस्ति, किंच इदन्त भिन्नः अस्ति। अतः अयं धातुः सर्वथा एव आत्मनेपद निमित्तहीनः अस्ति। एवंच आत्मनेपद निमित्तहीनत्वात् अस्मात् विहितस्य लस्य स्थाने परस्मैपद संज्ञक प्रत्ययस्य प्राप्तिः अस्ति। तदेव अत्र लिखितमस्ति भूसत्तायाम्। अत्र भूधातोः धातुः अनुदात्तेद् भिन्नः अस्ति, ङिदन्त भिन्नः अस्ति, स्वरितेद् भिन्नः अस्ति, किंच इदन्त भिन्नः। अतः तादृश भूधातोः वर्तमान काल वृत्तित्व विवक्षायां वर्तमाने लट् इति सूत्रेण लटि अनुबंध लोपे भू ल इति जाते लस्य स्थाने कर्तरि परस्मैपदं सिद्धम्। अधुना अत्र लस्य स्थाने कर्तरि अर्थे परस्मैपद संज्ञक प्रत्ययानां प्राप्तिः अस्ति। तत्रापि परस्मैपद संज्ञक प्रत्ययाः नव सन्ति। ततश्च तिवादि नवके युगपत् अत्र पर्यायेण प्राप्तिः भवति। ततश्च एतेषां नव प्रत्ययानां पर्यायेण प्राप्तौ सत्यां युष्मद्विपदे समानाधिकरणे स्थानिन्यपि मध्यमः युष्मद्युत्तमः शेषे प्रथमः इति व्यवस्थां वक्ष्यन् तत्र प्रथमादि संज्ञां तावत् आह इति प्रथमा संज्ञा विधायकं सूत्रं प्रथमादि संज्ञा विधायकं सूत्रं तत्र आगच्छति। तत् सूत्रं वयं परस्मिन् वर्गे पश्यामः। तत्र प्रथमादि संज्ञा सूत्रमस्ति तिङस्त्रीणि त्रीणि प्रथमो मध्यमोत्तमाः इति। तत् सूत्रं वयं परस्मिन् वर्गे पश्यामः। अधुना अत्रैव समाप्यते। सर्वेभ्यो नमो नमः।